Hare Krishna everyone. Srimad Bhagavatam, Canto 1, Chapter 8, 10, 13, 17, 18, 19. ये सभी चैप्टर का इम्पोर्टेंट श्लोकास का पारायण अभी होगा. Total 32 verses. So I will recite tell the shloka number and recite that specific shloka for the benefit of all. Om Namo Bhagavate Vasudevaya. 1.8.18 कुन्त्योवाच नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृते परम् अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम् 1.8.19 मायाजवनिकाच्छन्नम् अज्ञादोक्षजम् अव्ययम् न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा 1.8.20 तथा परमहंसानां मुनीनाम् अमलात्मनां भक्तियोगविधानार्थं कथं पश्येमहि स्त्रियः 1.8.21 कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः 1.8.22 नमः पंकजनाभाय नमः पंकजमालिने नमः पंकजनेत्राय नमस्ते पंकजांघ्रये 1.8.23 यथा ऋषिकेशखलेन देवकी कंसेन रुद्धाति चिरं सुचार्पिता विमोचिताहं च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपद्गणात् 1.8.24 विश्वान्महाग्रे पुरुषाददर्शनात् असत्सभाया वनवासकृच्छ्रतः मृधेनेकमहारथास्त्रतः द्रौण्यस्त्रतश्च स्म हरेभिरक्षिताः 1.8.25 विपदः सन्तुता शश्वत् तत्र तत्र जगद्गुरो भवतो दर्शनं यत् स्यात् अपुनर्भव दर्शनम् 1.8.26 जन्मैश्वर्यश्रुतश्रीभिः एधमान मदपुमान् नैवार्हत्यभिदातुं वै त्वाम् अकिञ्चन गोचरम् 1.8.27 नमो किञ्चन वित्ताय निवृत्तगुणवृत्तये आत्मा रामाय शान्ताय कैवल्यपतये नमः 1.8.28 मन्ये त्वां ईशानम् अनादिनिधनं विभुं समं चरन्तं सर्वत्र भूतानां यन्मितः कलिः 1.8.29 न वेद कश्चित् भगवंश्चिकीर्षितम्
तवेहमानस्य नृणां विडम्बनं न यस्य कश्चिद्दयितोऽस्ति कर्हि चेत् द्वेष्यश्च यस्मिन् विषमामतिर्नृणाम् 1.8.30 जन्म कर्म च विश्वात्मन् अजस्या कर्तुरात्मनः तेर्यन्नृषिषु यादस्सु तत् अत्यन्तविडम्बनम् 1.8.31 गोप्याददे त्वयि कृतागसीदाम तावत् याते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् वक्त्रं निनीय भयभावनया स्थितस्य सा मां विमोहयति भीरपि यद्बिभेति 1.8.32 केचिदाहुरजं जातं पुण्यश्लोकस्य कीर्तये यदो प्रियस्यान्ववाये मलयस्येव चन्दनम् 1.8.33 अपरे वसुदेवस्य देवक्यां याचितोऽभ्यगात् अजस्त्वम् अस्य क्षेमाय वधाय च सुरद्विषाम् 1.8.34 भारावतारणायान्ये भुवो नाव इवो दधौ सीदन्त्या भूरि भारेण जातो ह्यात्मभुवार्थितः 1.8.35 भवेस्मिन् क्लिश्यमानानाम् अविद्या कामकर्मभिः स्मरणार्हाणि करिष्यन्निति केचन 1.8.36 शृण्वन्ति गायन्ति गृह्णन्त्यभीक्ष्णशः स्मरन्ति नन्दन्ति तवेहितं जनाः त एव पश्यन्त्यचिरेण तावकं ब्रवप्रवाहो परमं पदाम्बुजम् 1.8.37 अप्यद्य नस्त्वं स्वकृते हितप्रभो जिहाससि स्वित् सुहृदोऽनुजीविनः येषां न चान्यद्भवतः पदाम्बुजात् परायणं राजसु योजितां हसाम् 1.8.38 केवयं नाम रूपाभ्यां यदुभिः सह पाण्डवाः भवतो दर्शनं यर्हि ऋषिकाणां इवेशितुः 1.8.39 नेयं शोभिष्यते तत्र यथेदानीं गदाधर त्वत्पदैरङ्किता भाति स्वलक्षणविलक्षितैः 1.8.40 इमे जनपदा स्वृद्धाः सुपक्व औषधी वीरुदः वनाद्रीनद्युदन्वन्तः हेदन्ते तव वीक्षितैः 1.8.41 अथ विश्वेश विश्वात्मन्
विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमं छिन्धि दृढं पाण्डुसुवृष्णिषु 1.8.42 त्वयि मेऽनन्यविषया मतिर्मधुपते सकृत् रतिम् उद्वहताद् अद्धा गङ्गेवौगम् उदन्वती 1.8.43 श्रीकृष्ण कृष्ण सख वृष्ण्य ऋषभावनिदृग् राजन्यवंश दहना नापवर्गवीर्य गोविंद गोद्विज सुरार्तिहरावतार योगेश्वर खिला गुरो भगवन् नमस्ते 1.10.4 कामं ववर्ष पर्जन्यः सर्वकामदुघामहि तिषिचुस्म व्रजान् गावः पयसोधस्वतीर्मुदा 1.13.10 भवद्विधा भागवताः तीर्थभूता स्वयं विभो तीर्थीकुर्वन्ति तीर्थानि स्वान्तस्थेन गदाभृता 1.13.47 अहस्तानि सहस्तानाम् अपदानि चतुष्पदाम् फल्गुनि तत्र महताम् जीवो जीवस्य जीवनम् 1.17.38 सुत उवाच अभ्यर्थितस्तदा तस्मै अभ्यर्थितस्तदा तस्मै स्थानानि कलये ददौ द्यूतं पानं स्त्रियः सूना यत्र धर्माश्चतुर्विधः 1.18.13 तुलयाम लवेणापि न स्वर्गं न पुनर्भवम् भगवत्सङ्गिसङ्गस्य मर्त्यानां किम् उताशिषः 1.19.15 तम्मोपयातं प्रतियन्तु विप्राः गंगा च देवी धृतचित्तमीशे द्विजोपसृत कुहकस्तक्षको वा दशत्वलं गायत विष्णुगाताः हरे कृष्णा कृष्ण कृष्ण हरे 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 रामा राम राम हरे हरे